त्वामाहुर्विप्रथमम् कवीनाम् नरते त्वत्क्रियते किञ्चनारे महामर्कम् मघवन् चित्रमर्च अभिज्ञानो मघवन्नाथमानान् सखे बोधिपदपदे सखीनाम् गणानाम् त्वा गणपतिम् हवामहे कविम् कवीनामुपमश्रवस्तमम् ज्येष्ठराजम् ब्रह्मणाम् ब्रह्मणस्पदाय गणपतिर्देवता ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात्। एकदन्तम् चतुर्हस्तम् पाशवङ्कुशधारिणम् पदम् च वरदम् हस्तैर्बिभ्राणम् मूषकध्वजम् रक्तम् लम्बोदरम् शूर्पकर्णकम् रक्तवाससम् रक्तगन्धानुलिप्ताङ्गम् रक्तपुष्पैः सुपूजितम् भक्तादकम्पिनम् देवम् जगत्कारणमच्युतम् आविर्भूतम् च दृष्ट्यादौ प्रकृतेः पुरुषात् परम् एवम् ध्यायति यो नित्यम् स योगी योगिनाम् वरः। नमो व्रातपदले नमो गणपदले नमः प्रमथपदले नमस्ते स्तु लम्बोदराय शिवसुताय श्रीवरदमूर्तये नमो नमः। एतदथर्वशी।